तस्यै देव्यै नमो नित्यं नित्यमेव नमो नमः नमस्ते पार्श्वयोपृष्ठे नमस्ते पुरतोम्बिके नम ऊर्ध्वं नमश्चाधः सर्वत्रैव नमो नमः कृपां कुरो मा देवि अनन्तकोटिब्रह्माण्डनायिके जगदम्बिके जयदेवि जगन्मातर जय देवी परत्परे जय श्रीभुवनेशाने जय सर्वोत्तमोत्तमे कल्याणगुणरत्नानाम् आकरे भुवनेश्वरि प्रसीद प्रसीदजगदोत्तरण्य जगतोरणे श्रीनारायणोवच इति देववच श्रुत्वा प्रगल्भं मधुरं वचः उवाच जगदम्बासा मत्तको किल भाषिनी देव्युवाच प्रसन्नाहं सदा देवा वरदेश शिखामणि ब्रुवंतो विभुधा सर्वे यदेव देवीवाक्यम् सुराश्रुत्वा प्रचुरदुःखस्य कारणं दुष्टदैत्यस्य चरितं जगद्बाधाकरं परम् देवब्राह्मणवेदानां खेलनम् नाशनं तथा स्थानभ्रंशम् सुराणां च कथयामासुरादृताः ब्रह्मणो वरदानं च यथावत्ते समुचिरे श्रुत्वा देवमुखाद्वाणीं महाभगवती सदा प्रेरयामासहस्तस्थान् भ्रमरान् भ्रामरीस्तदा पार्श्वस्तानग्रभागस्तां नानारूपधरांस्तथा <coughs> मासबहुशो यैर्व्याप्तं भुवनत्रयं मटचीयोतवत्तेषां समुदायस्तु निर्गतः तदान्तरिक्षं तैर्व्याप्तम् अन्धकारक्षिताबभूत् देविपर्वतशृङ्गेषु द्रुमेषु विपिनेष्वपि भ्रमरायेव सञ्जाता तदद्भुतमिवाभवत् ते सर्वे दैत्यवक्षांसि धारयमासुरोद्गताः नरं मधोहरं यद्वन् मक्षिकाकोपसंयुताः उपायो न च शस्त्राणां तथास्त्राणां तदाभवत् न युद्धं न च सम्भाषा केवलं मरणं खलु यस्मिन् यस्मिन् स्थले ये ये स्थिता दैत्या यथा यथा तत्रैव च तथा सर्वे मरणं प्रापुरुत् मयाः परस्परं समाचारो म तदा क्षणमात्रेण ते सर्वे विनष्टादैत्यपुङ्गवाः कृत्वेत्तं भ्रमराकार्यं देवी निकटमाययुः आश्चर्यमेतदाश्चर्यमिति लोकासमुचिरे किं चित्रं जगदम्बाया यस्या मायेयमीदृशीये ततो देव गणा सर्वे ब्रह्मविष्णो पुरोगमाः निमग्नाहर्षजलधो पूजय मासुरम्बिकां नानोपचारैर्विविधैर्नानोपायनपाणयः जयशब्दं प्रकुर्वाणा मुमुच्छसुमनांसि च दिवि दिन्दुन्धुभयोनिधुर्नृतुश्चाप्सरोगणाः पेटुर्वेदान्मुनिःश्रेष्ठ गन्धर्वाद्याजगुस्तथा मृदङ्गमुरजा वीणाढक्काढमरुनिस्वनैः घण्टाशङ्कनिनादैश्च जगत्त्रयम् नानास्तोत्रैस्तदा स्तुत्वा मुज्ञाधायाञ्जलिंस्तथा जय मातजयेशानि एवं सर्वे समुचिरे ततस्तुष्टामहादेवी वरान् दत्वा पृथक् पृथक् स्वस्मिंश्च विपुलां भक्तिं प्रार्थिता तैर्दोचतां पश्यतामेव देवानाम् अन्तर्धानं गता ततः इति ते सर्वमाख्यातं भ्रामर्याश्चरितं महत् पठतां शृण्वतां चैव सर्वपापप्रणाशनं श्रुतमाश्चर्यजनकं संसारार्णनवतारकम् एवं मणूनां सर्वेषां चरितं पापनाशनं पापनाशनम् देवीमाहात्म्यसंयुक्तम् पठन् शृण्वन् शुभप्रदम् पठते नित्यं निशं नरः सर्वपापविनिर्मुक्तो देवी सायुज्यमाप्नुयात् इति भागवते महापुराणे अष्टादशसहस्र्यां संहितायां दशमस्कन्धे भ्रामरीचरित्रवर्णनं नाम त्रयोदशोऽध्यायः इति दशमस्कन्धः समाप्तः